ध्यायेत् हेमाम्बुजारूढां वरदाभयपाणिकाम् आयुष्यदेवतां नित्याम् आश्रिताभीष्टचित्तिताम् आयुर्देवी महाप्राज्ञे चुदिका गुहवाचिनी पूजिता पर्या भक्त्या दीर्घमायुप्रयच्छ मे चिङ्गस्कन्दकथं देवी चतुर्हस्तं त्रिलोचनां शक्तिशूलकथा पद्मतारिणीं चन्द्रमौलिकां विचित्रवस्त्रसंयुक्तां स्वर्णाभरणभूषितां चिङ्गस्कन्दकथं देवी चतुर्हस्तां त्रिलोचना चिङ्कस्कन्दकदेवि दे सुरासुरसुभुजिते प्रभवात्यप्तके सङ्गे आयुर्देवी नमोऽस्तु ते आयुर्देवि नमस्तुभ्यं वर्षदेवी नमोऽस्तु ते आयुर्देहि बलं देहि सर्वरिष्टं व्यबोहये आयुष्मतात्मिकां देवी करालवदन उज्ज्वलां घोररूपं सदा ध्यायेत् आयुष्यं याचयाम्यहम् सुपं भवतु कल्याणी आयुरारोग्यसम्पतां सर्वशत्रुविनाशाय आयुर्देवी नमोऽस्तु ते षष्ठांशां प्रकृतैर्सिद्धां प्रदिष्टाभ्य च सुप्रभां सुभ्रतां चाभिशुभतां दयारूपं जगत्प्रसू देवी षोडशवर्षां तान् शाश्वतस्तिरयौवनं बिम्बुद्धिं सुदतीं सुद्धां शरच्चन्द्रनिबाननाम् नमो देव्यै महादेव्यै सिद्धायै शान्त्यै नमो नमः सुभायै देवसेनायै आयुर्देव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः श्रुक्ष्यै षष्टाञ्चरूपायै सिद्धै नमो नमः मायायै सिद्धयोगिन्यै युर्देव्यै नमो नमः चारायै सारदायै च परादेव्यै नमो नमः बालरिष्टहरे देवी आयुर्देव्यै नमो नमः कल्याणदायै कल्याण्यै बलदायै च कर्मणा सुदसत्त्वस्वरूपायै वन्दितायै ऋणां सदा वर्जितक्रोतहिंसायै आयुर्देव्यै नमो नमः प्रत्यक्षायै स्वभक्तानाम् आयुर्देव्यै नमो नमः देवरक्षणकारिण्यै आयुर्देव्यै नमो नमः आयुर्देव्यै नमो नमः